लम्बं ब्रह्मचारी यतीश्वरः वर्गलोकनायकं सम्पूर्णपरमात्मनरक्षकः आशापाशविबन्धनमुक्तः शौचाशौच विवर्जितयुक्तः शून्याकारे समरसमज्ञः शुद्धविशुद्ध सततसमज्ञः दत्तात्रेयनाथोत्तमं सुखदं परमानन्दसागरम् चित्कीर्तिभूषणं वन्दे स्मर्तु गामे समाहवतु हर्षवर्धनं वन्दे कौवल्य सकलागम पूजितं वन्दे स्मर्तु गा संसारतम नाशनं संकल्प सङ्कल्पदुःखधनम् तापत्रयं निवारकं वन्दे स्मर्तु गा मे संशयार्णव खंडनम दोष त्रय विभेद ब्रह्म प्रकाश आत्मान वंदे स्मर्तो गामी समावात नमस्ते कालाग्नि शमनाय योगी जगत नमस्तुते नमस्ते अत्रिपुत्र य दत्तात्रेयाय नमस्तु ते नमस्ते लीलाविश्वम्भराय अवधूताय नमस्तु नमस्ते अन्नसुव्यानन्दनाय दिगम्बराय नमोस्तु नमस्ते सत्त्वस्वाध्याय सत्त्वसाक्षिणे नमोस्तु नमस्ते गुह्यत्तमाय चिदविलासाय नमस्तु ते नमस्ते क्षेत्र धारा नमोस्तुते नमस्ते रूप भगनापुते नमोस्तुते श्री दत्तात्रेय पाही मां प्रसिद्ध दिगंबर क्षमस्व अवधूत रक्ष रक्ष श्री मम इति श्री दत्तात्रेयाय स्तुति संपूर्ण शुभम भवतु